अथ श्री त्रिपुरा महात्म्य खण्डे नवमो अध्यायः चिन्तयित्वा चिरं शक्रस्तज्जये कृतनिश्चयः बलदर्पसमन्नम्रो वज्रमुद्यम्य सत्वरः जगामारुइह जीमूतम यत्र सा संस्थिता दृष्ट् सुकुमराी पद्मकर्चस स्वौंदर्यजितानेकोटिंदर्प सौभा दूरे स्थित पाप्रच्छ तेजस मुषिते क्षण कां पद्मि व्याप्यांग प्रभया जगत्

माया दृष्टा सुचारवंगी वंगे भुजाः श्लेष्ठा दशको ज्वला वदशि ग्रहं माया प्रिष्टा सत्यमत्रो यथास्थितम् तच्छूर्त्वा शक्रवचनम् परांभा प्राहतम् प्रति कस्तवं किमर्थं सम्प्राप्तः किं बीरियस्तवं किं श्रुवा वृत्त तव त मम संस्थित शुवा वचो दिव्याहशक्र सहस्रदृक् शुणु मे वचनम सम्यहम सुरपुरेशतुस्त्रिभुवन शिभ भोक्ता महाबल स्वाम जिज्ञासुरिह प्राप्तो नान्योस्ति भुवने क्वचित बलेन यशसा लक्ष्मीया तुल्यो वीरयेण संपदा सदा भुवनशास्ताहं देवा मम बशं बदाह वज्रं मम आयुधं चैतद अमोघं सर्वदुस्सहं एते नमहृते नैव न जीवन यास्यति क्वचित् बहवो दानवा दैत्या महाबल पराक्रमाः सकृद् वज्रस्य संस्पर्शात् कृतान्त शरणं गताः बलः पाकोथनमुचिर् वृत्रस्त्वाष्ट्रोपि समस्तलोकजेता गता पराभवम् बहुनात्र कि मे तोल्यबल क्वचि जानी महेन्द्राख्यम महाबलराक्रमंद्रवचनम श्रुत्वा प्राहसा परमेश्वरी नूनमिन्द्रमया ज्ञातस्त्वम् कश्यपतनूद्भवः इदम् तृणम् सुनिहितम् तवाग्रे लघु बल्वजम् यत्किञ्चित्तव वीर्यम् वा वज्रस्यापि शतक्रतो प्रदर्शयास्मिन्नो चेत् वैश्वानरमुखा इव पलायमानम् पश्यामि ंद्रम ह्रियाम्यवचो दक्रस्फुरीताधर उद्यम्य वज्रम प्रहर्तुं प्रहर्तमे उद्यते स्वायुधे शक्रे सहसा ज्वलिता दिश तस््रे स्थि चोद वज्रहस्तेति कोपने स्मितमीषच्चकाराम्ब हसत्कोटीन्दुचन्द्रिकम् रुद्यतः सायुधः करः संस्तम्भितस्तथा पादो वाङ्नेत्रादीन्द्रियाणि च ईषन्ना शक्तो हस्तादिकमपि स्वयम् एवम् संस्तब्धसर्वाङ्गो मघवा लिखिता कृतिः वक्तुम् कर्तुम् प्रचलितुम् नेष्ट ईषदपीश्वरः एवम्भूतम् सहस्रक्षम् दृष्ट्वा काष्ठनराकृतिम् अन्वतप्यन्तबिबुधा भयेना परिवेपिताः दीना नष्टेश्वरा देवा हाहेत्युच्चैर्विचुक्रुषुः अथेन्द्रस्तब्धमात्मानमपराधात् स्वयम् विदन् तत्कालापदरक्षणार्हम् स स्माराङ्गिरसम् गुरुम् तदा संस्मृतमात्रस्तु हरिणाङ्गिरसो मुनिः देव्याकृतम् मदशमम् ज्ञात्वेन्द्रस्याभ्यगात्वरन् योगिराजः सुमेधावी ज्ञातज्ञेयपरावरः क्षणेन तत्र सम्प्राप्तो यत्रेन्द्रस्तु जडीकृतः दृष्ट्वा बुधगणाः सर्वे जीवमिन्द्रावनक्षमम् श्रोतोऽभिरुह्यमानानाम् नौ प्राप्तिरिव सम्बभौ गीष्पतेर्दर्शनादेव माश्वस्तास्त्रितशास्तदा एतस्मिन्नन्तरे तत्र धिषणो दीर्घदर्शनः विश्वेश्वरीम् समालोक्य हर्षरोमाञ्च पीवरः आनन्दाश्रुकलारुद्धनेत्रो मूर्ध्नि कृताञ्जलिः साष्टाङ्गम् प्रणिपत्याथो गद्गदस्वरसंयुतः बद्धाञ्जलिः परामम्बामीडितुम् समुपाक्रमत् गूढाशायामोदभरैर्वाक्पुष्पैः पूजयन्निव जय जय शङ्करि जगदभयङ्करि विधिमुख किङ्करि वेदनुते दुष्टभयङ्करि शिष्टशुभङ्करि सकलभशङ्करि पाहि सुरान् जगता जनन स्थित हरणादिषु सेवा पदपंकजसे करुणालेशा प्रभवंती यदि तव कुणेशनों विबु गणेशोप्यतिमू नेदम् चित्तरम् त्वद्विमुखोऽपि न क्वचिदीशः परमेशः विधिहरिमुख्या अपि तव लीलाम् नाप्रभवः स्युर्वर्णयितुम् तत्र कथम् मम शक्तिः स्तोत्रे तव च प्राचस्तव निश्वसी विधि हिमुख्या लीलाजनित सकल तत्ते नीद्ध्यवरास्ताम स्वाश्रितलोकालोकगणा बपुराद्यांश्रितलोकागणा न्यि तव शरणं स्वं विभवम् श्रुत्वा ननुभासि तन्तुभिरोतः प्रोतो यद्वत् पट इह हेम्ना कटकाद्यम् प्रोतं तद्वत् कलया त्रिपुरे परमपरम् वर्णाद्या अपि

तत्वांस्तोतुम कहाशक्ता दिनमानी विम्बात किरणगणा इव तस्यास्तुत्ता हो सकलमभूत तस्मात्त्वत्वो नन्यत किंचन दृश्याद्रिश्यम जगदकिलं देवेशित्वदुर्घटाशक्त्या च्छादितनेत्रास्त्वद्रूपम् जानीयुस्ते कथमिह विबुधाः पालय सर्वान् सुरसङ्घान् एष महेन्द्रस्तव पदसविधे स्तब्धतनुस्त्वाम् न विजानन् ईषद्दृष्ट्या करुणारसया पाहि शतक्रतुमममरेशम् इति संस्तुत्य गीर्वाणगुरुः परमहेश्वरीम् नत्वा भूयः प्रार्थनया प्रसादम् योजयद्धरौ अथ तस्याः कृपा पीयूष सम्प्लुतः इन्द्रः पुरेव प्रकृतिम् गतोऽहम् स्तम्भवर्जितः ज्ञात्वा विश्वेश्वरीम् सम्यग्गुरोर्वाक्याद्यथाविधि भक्त्या परमया युक्तो देवीम् सर्वोत्तमोत्तमा पराशक्तिम् सर्वजगन्निदानम् शुद्धचिन्मयीम् भूयः प्रणम्य साष्टाङ्गम् कृताञ्जलिपुटो हरिः भक्त्या गृहीतसु स्वान्तः किञ्चिद् ह्रीनतकन्धरः अस्तौ शील्लोकजननीम् मधुकोमलवागणैः शृण्वताम् सर्वदेवानां सविधे बलशासनः तै कृपा दृष्टिशा छिन्नो मयासुबंधन नमस्ते त्रिपुरे मातर नमः परशिवाश्रिए नम कारणसत्वाख्यपरानंदत्म ि कारण सदसद वस्तु सतते त्वत्तः सकलमुत्पन्नम् त्वयि सर्वम् प्रतिष्ठितम् त्वयि प्रलीयमानम् च त्वम् सत्यम् सर्ववस्तुषु मृत्तिकेव घटादीनाम् भूषणानाम् च काञ्चनम् नान्यत्वत्तो लेशतोऽपि जगदेतद्भवेत् क्वचित् जलम् विनाशैत्यमिव प्रकाशोऽग्नेरिव क्वचित् द्युमणेः शक्तयो यद्वत् किरणाः संस्थितास्तथा त्वत्तः सकलवस्तूनि विभान्ति परमेश्वरी विधौ हरौ शिवे तद्वद् अन्यस्मिन् देवताभिधे यत्सारमस्ति तत्सर्वम् तव शक्तेर्विजृम्भितम् नामाकृतिक्रियाहीना संविन्मात्रैकरूपिणी अनुग्रहाय लोकानाम् रूपम् नामा क्रियापिते। तस्मादनन्यः सततम् पुरुषार्थेच्छुरन्वहम् स्वामेव भक्त्या सेवेतो श्रिता चिंतामणिं शिवे त्वयि प्रसन्ने किमिहास्य लभ्यं त्वय्य प्रसन्ने किमिहास्ति लभ्यं विहाय सेवां जगदीश शक्तै वृथैव चान्यत्र रता विमूढाः मितेश्वरेणापि हि सम्प्रबद्धा विना तदाराधनतो न मुक्ताः महेशक्त्या दृढसम्प्रबद्धास्तदप्रसादात् कथमस्तु मुक्तिः अनादिशक्त्या तव मायया वै बद्धा हित्वात्मशक्तिम् परदेवताम् त्वाम् दैवाभिधान् भिन्नरूपान्नमन्ति त्वमेव सर्वाद्यतया परात्परा त्वत्तो जातो देवताख्याः कथम् स्युः यद्वद्हेम्नोऽन्यो न भूषा गणः स्या दाह्या शेषा स्तद्वदीशादिदेवाः ईशाद्येष्वप्यन्ततस्त्वीश्वरत्वम् सर्वे श्यास्तेऽनुग्रहस्यैवलेश तद्व्यामोहो हित्वा कुल्यान्वेषकादावदग्धाः सत्वं मूढं मृतके देहकाख्ये सर्वे शत्वाद्याभिमानेन युक्तं मातर्भूयस्त्वघकृत्यं दुरीहं त्वत्तोन्याका रक्षितुं मां समर्था सातुम विश्व प्रसवित्री परांभा सर्वमेघम क्षण्तु न प्रार्थियः स्वेतोके मातुरेशा क्षण्तिर्यस्मात सहजा सुप्रसिद्धा योहम् ते स्तब्धकायो भवम् वै नैतद्रोषादपि तेऽनुग्रहः स्यात् रोषे सर्वम् भस्मशेषम् समीयान्मातु स्तोके तर्जनैवातिदुष्टे एवम् बहुविधैर्वाक्यैः स्तुत्वा पीयूषसंश्रवैः क्षमापयत्पराम् देवीम् महेन्द्रो भक्तिनिर्भरः शक्रमेवम्विधम् दृष्ट्वा पावकाद्यादिवौकसः ज्ञात्वा ताम् लोकजननीमपराधमपि स्वकम् भीताः प्राञ्जलयो नेमुर् दंडवच्चरण स्तुवाध सूक्तस्ता क्षायामासुरंबिका तदा सा पर विधि मुख्यापति प्रसन्ना कल्याणी कल्याणं परमं वचह

वशे शक्र सदा भवो अन्ये देवास्तद्वशे च तिष्ठन्त्वग्निपुरोगमा मयि सन्ततसन्न्यस्तभावा भवथ सात्त्विकाः विधातृमुख्या यूयम् च सृष्ट्यादिकरणोद्यताः ध्यायं तो माम सदा स्वात्म संबिदेक स्वरूपिनीम एवं तस्या बच्चा श्रुत्वा धात्री मुख्या सूर्यश्वरा नत्वा त्वा बद्धांजलि पुटा प्रार्थयामा सुरंभिकम् मातरस्मा कमनिषम तव पादाब्जदर्शनम् त्वयि चानन्यभक्तिश्च भूयादेतन्महेश्वरी एतावति समृद्धे तु सर्वम् सम्पन्नमेव नः प्राप्ते कल्पतरौ चान्यन्नाप्राप्यम् शिष्यते क्वचित् भक्तिलक्ष्मीसमृद्धानाम्

श्रये त्वत्पादपङ्कजम् सदा नो दिश सद्भक्तिम् किमन्याचिते नः इति ब्रह्मादिवाक्यम् सा श्रुत्वा लीलात्तविग्रहा उक्त्वा तथा ततस्तत्रैवान्तर्धीयत अन्तर्धिमागता यान्तु तस्यामिन्द्रादयः सुराः विधिम् हरिम् शिवम् नत्वा बद्ध्वाञ्जलिमथो वचः प्राहुर्विनीतभावेन प्रश्रयावनतेन च विधे मुरारे शम्भो नः कृपयार्हथ रक्षितुम् परापराधान्महतः कथञ्चिद्गुरुणा वयम् मोचिताश्चाथ वाञ्छामस्तद्रूपम् वास्तवम् तु यत् तज्ज्ञातुम् कृपयास्मभ्यम् वदन्तु श्राव्यमस्ति चेत् तद्गतीनथ किम् कुर्मो दिशन्त्वाज्ञामतः परम् इतीन्द्रादिवच श्रुत्वा मुरारी ही प्राह सस्मित शतक्रतो शृणुवचो मम संयतमानसः इयं तु परमा या समस्त विभावना सा शक्ति ही परमेशस्य विमर्शाख्या महत्तरा महाकाशात्मिका यस्याम् जगदेतद्विराजते सेयम् द्रष्ट्रात्मना भूत्वा जगद्व्याप्यव्यवस्थिता दृश्यते यज्जगदिदामिति तद् रूपमुच्यते दृश्यन्तु द्विविधम् प्रोक्तम् कालदेशविभेदतः कालः क्रियामयरयो देशो मूर्तिमयः स्मृतः वर्णः पदम् तथा मन्त्र इति कालस्त्रिधा स्थितः कलातत्त्वम् च भुवनमिति देशोऽपि वैत्रिधा षड्वनाम्ना चैतत्तु प्रोक्तम् षट्सङ्घरूपतः स्वकारणात्मकम् कार्यम् तरोर्बीजात्मता यथा तेन वर्णादयः कालः कलादिर्देश उच्यते द्रष्टुस्तद्वयनिर्भानाद्द्रष्ट्रात्मकमुदीरितम् तस्मादखिलमेतद्वै द्रष्टृरूपमुदीरितम् तम् द्रष्टारम् स्वात्मरूपम् चितिशक्तिस्वरूपिणम् दृश्यदेहादितो भिन्नम् मत्वा ताम् ज्ञातुमर्हसि इदम् सङ्ग्रहतः प्रोक्त मात्मशक्त्यवबोधनम् नासकृच्छ्रवणाल्लभ्यम् तदुरूपम् परमेश्वरम् अनन्तजन्मस्वभ्यस्तमिथ्यामार्गनिषेविणा तस्मादेतन्मया प्रोक्तम् धृत्वान्तः श्रद्धया सदा तत्पादभक्त्या तस्यान्तमचिरेणाधिगच्छसि शक्रपावकमुख्यैस्त्वम् द्युलोकमनुपालय स्वस्वकार्ये नियुङ्क्षयितान् सततजाग्रतः सदा हृदि महाशक्तिम् भावयन्नुक्तमार्गतः अधिगच्छाभयम् मार्गमञ्जसा त्वम् शतक्रतो एवम् मुरारिवचनम् श्रुत्वा बलभिदादयः प्रदक्षिणी कृत्यधात्री मुखान् लोकेश्वरान् सुराः प्रणम्याज्ञां समादाय जगमुहो स्वं स्वं ईशानो हरिधात्रिभ्याम भक्त्या सम्यक् सभाजितः पश्यतो तत्क्षणे नैव गतोऽन्तर्द्धिम् महेश्वरः अथ नारायणम् ब्रह्मा स्तुत्वा नत्वा यथाविधि ययौ स्वभवनम् राम सर्वलोकपितामहः एवं सा महाद्भुततरक्रिया सर्वदेवोत्तमा सर्वसाक्षिणी विश्वमोहिनी ननु श्रुतम् भार्गवै तत् कुमार्याख्यानमद्भुतम् यत्र सा परमाशक्तिः कुमारी, परमा कुमारी बपुषा स्वयम् इन्द्रादीनाम् मोहनाशमकरोत्परदेवता इदमाख्यानमशुभो नाशनम् शृण्वताम् सदा श्रीपरापादसद्भक्तिवर्धनम् पावनम् महत् श्रोतव्यमेतत्सतम् त्रिपुरा प्रीतिमिच्छता इति, इति त्रिपुरा त्रिपुरारहस्ये माहात्म्यखण्डे नवमोऽध्यायः